आगे की कथा कुछ इस प्रकार है कि राजा महासेन के यहाँ से वासवदत्ता की धात्री वसुंधरा और कांचुकीय उनका संदेश और वासवदत्ता और उदयन के विवाह का चित्र ले आते हैं। रानी पद्मावती वासवदत्ता के चित्र को देखकर राजा से कहती है कि ऐसी ही सूरत की स्त्री तो मेरे पास भी है। राजा के अनुरोध पर वो वासवदत्ता को अवंतिका के भेष में बुलाती है। उधर योगंधरायण अपना भेष बदलकर अपनी बहन अवंतिका को लेने के लिए पहुंच जाते हैं। वासवदत्ता को पहचान लिया जाता है और योगंधरायण सारा वृतांत बता देते हैं। सब रहस्य खुल जाता है और राजा सपरिवार उज्जैनी में महासेन के यहाँ जाने के लिए तैयार हो जाते हैं। इस सारी कथा का घटनाक्रम किस प्रकार घटित होता है आप स्वयं देखिए और मुझे आज्ञा दीजिए। अव्या असंभावनीयम एतन उदक स्नान संकीर्तनेन तत्र भवतीं चिंतयता सा स्वप्ने दृष्टा भवेत्। एवं मया स्वप्नो दृष्टः। यदि तावदया स्वप्नो धन्यं प्रतिबोधनम् अथायं विभ्रमो वा स्याद् विभ्रमो यस्तु मे चिरम्। भो वयस्य एतस्मिन् नगरे अवन्ति सुन्दरी नाम यक्षी प्रतिवसति सा त्वया दृष्टा भवेत्। न न स्वप्नस्यान्ते विबुद्धेन नेत्र विप्रोषिताञ्जनम् चारित्रमपि रक्षन्त्या दृष्टम् दीर्घालकम् मुखम् संत्रस्तया देव्या तया बाहुर्निपीडितः स्वप्नेऽप्युत्पन्न संस्पर्शो
नेदानीं भवान् अनर्थ चिन्तयित्वा एतेतु भवान् चतुशालं प्रविशामः। एतु भवान् जयत्यु आर्यपुत्रः अस्माकं महाराजो दर्शको भवन्तमः। एष खलु भवतो अमात्यो रमणवान् महता बलसमुदायेनो प्रियातः खल्वारुणिम् अभिघातयितुं तथा हस्ते स्वरथ पदातीनि मामकानि विजयांगानि सन्नद्धानि तद उत्तिष्ठतु भवान्। अपि च भिन्नास्ते रिपवो भवद्गुणरता पौराः समाश्वासिताः पार्षणो यापि भवत्प्रयाण समये तस्या विधानं कृतं। यदि यत् साध्यम् अरिप्रमाथ जनन् तन्मया अनुष्ठितं। तीर्णा चापि बलैर्नदी त्रिपथगा वत्साश्च हस्ते तव। बाढम् अयम् इदानीम् उपेत्य नागेन्द्र तुरंग तीर्णे तमारुणिं दारुण कर्म दक्षम्। विकीर्ण बाणो कृतरंग भंगे महान वाभे युधि नाश्यामि। आर्य वंदे। आर्य अहं विजया। किं क्रियताम्? भवती निवेद्यताम् वत्स राज्य लाभ प्रवृद्धो दयायुद्दयनाय एष खलु महासेनस्य सकाशाद् रैभ्यस्य गोत्राः काञ्चुकीयाः प्राप्ताः। तत्र भवत्या च अंगारवत्या प्रेषित आर्या वसुन्धरा नाम वासवदत्ता धात्री च प्रतिहारम् उपस्थितावतीति। आर्य अदेशकालः प्रतिहारस्य। कथं देशकालो नाम? शृणोत्व आर्यः। अद्य भर्तुः सूर्यामुख प्रासाद गतेन केनापि वीणा वादिता। तां च श्रुत्वा भर्तृभणितम् घोषवत्या इव शब्द श्रूयते इति। ततस्ततः ततस्तत्र गत्वा पृष्टः कुतोऽस्य वीणया आगमिति। तेन भणितम् अस्माभिर नर्मदा तीरे कुर्च गुल्म लग्ना दृष्टा। यदि प्रयोजन मनया उपनीयताम् परत्र इति ताम् चोपनीताम् अंके कृत्वा मोहं गतो भरता। ततो मोह प्रत्यागतेन बाष्पपर्या कुलेन मुखेन परत्र भणितम्। दृष्टासि घोषवती सा खलु न दृश्यते इति। आर्य इदृशो नवसरः कथं निवेदयामि? भवती तद आश्रयमेव। आर्य इयं निवेदयामि। एष भर्ता सूर्यामुख प्रासादात् अवतरति। तदिहैव निवेदयिष्यामि। भवती तथा। आर्य तथा। श्रुति सुख निनिदे
कथं नु दिव्याः स्तनयुगले जघनस्थले च सुप्ता विहगगण रजो विकीर्ण दंडा प्रतिभय मध्युषिता अस्यरण्यवासम् अपि च अस्निग्धासि घोषवती श्रोणी समुद्वहन पार्श्व निपीडितानि खेद स्तनांतर सुखान्युप गुहितानि उद्देश्य माम च विरहे परिदेवितानि वाद्यांतरेषु कथितानि च सस्मितानि अलम इदानीं भवान अतिमात्रम संतप्य वयस्य मामेवं चिर प्रसुप्तः कामो में वीणया प्रतिबोधितः ताम तु देवीं न पश्यामि यस्या घोषवती प्रिया वसंतक शिल्पी जन सकाशान वयोगाम घोषवतीं कृत्वा शीघ्रमानय यद भवान आज्ञापयति। जयन्तु भर्ता एष खलु महासेनस्य सकाशात् रैप्यसगोत्रः काञ्चुकीयो देव्या अंगारवत्या प्रेषयत्। आर्या वसुन्धरा नाम वासवदत्ता धात्री च प्रतिहारम् उपस्थिता। तेन हि पद्मावती तावत् आहूयताम्। यद् भर्ता आज्ञापयति। किन्नु खलु शीघ्रम् इदानीम् अयं वृत्तान्तो महासेनेन विदितः? एतवे तु भर्तृतारिका। जयत्वा आर्यपुत्रः। पद्मावती किं श्रुतं? महासेनस्य सकाशात् रायभ्यः सगोत्रः काञ्चुकीयः प्राप्तः। तत्र भवत्या च अंगारवत्या प्रेषितार्या वसुन्धरानां वासवदत्ता धात्री च प्रतिहारम् उपस्थिताविति। आर्यपुत्र प्रियं मे ज्ञातिकुलस्य कुशल वृत्तान्तं श्रोतुम्। अनुरूपम् एतत् भवत्याभिहितं। वासवदत्ता स्वजनों में स्वजन इति। पद्मावती आस्यताम्। आर्यपुत्र किं मया समुपविष्ट एतं जनं द्रक्ष्यति? को अत्र दोषः? आर्यपुत्रस्यापरः परिग्रहः इत्युदासीनमेव भवति। कलत्र दर्शनाहर जनं कलत्र दर्शनात् परिहर्तेति बहु दोषम् उत्पादयति। तस्मात् आस्यताम्। यद् आर्यपुत्र आज्ञाप्येहि। आर्यपुत्र तातो वा अम्बा वा किन्नु खलु भविष्यति इत्याविघ्नेव संवृत्ता। पद्मावती एवमेतत् किं वक्ष्यतीति हृदयं परिशङ्कितं मे। कन्या मयाप्यपहृता न च रक्षिता सा। भाग्यैश्चलैर्महद्वाप्तगुणोपघातः पुत्रः पितुर्जनितरोष इवास्मि भीतः। आर्यपुत्र न किं शक्यं रक्षितुं प्राप्तकाले? जयन्तु भर्ता एष काञ्चुकीयो धात्री च प्रतिहारम् उपस्थितौ। शीघ्रं प्रवेश्यताम्। यद् भर्ता आज्ञापयति।
सम्बन्धि राज्यमिदमेत्य महान् प्रहर्षः स्मृत्वा स्मृत्वा पुनर्नृपसुता निधनं विषादः किं नाम दैव भवता न कृतं यदि स्यात् राज्यं परैरपहृतं कुशलं च देव्याः। जयत्वार्यपुत्रः। जयतु भर्ता। पृथिव्यां राजवंशायानाम् उदयास्त मया प्रभु अपि राजा स कुशली मया कांक्षित बान्धवः। अथ किं कुशली महासेनः इह अपि सर्वगतं कुशलं पृच्छति। किम् आज्ञापयति महासेनः? सदृशम् एतद् वैदेहीपुत्रस्य नन्वासनस्थेनैव भवता श्रोतव्यो महासेनस्य सन्देशः। यदाज्ञापयति महासेनः। दृष्ट्या परैरपहृतं राज्यं पुनः प्रत्यानीतमिति कुतः कातरायिप्यशक्ता वा नोत्साहस्तेषु जायते। प्रायेण हि नरेन्द्रश्रीः सोत्साहेरैव भुज्यते। आर्य, अहं वजितः पूर्व तावत् सुतः सह लालितो दृढं परहिता कन्या भूयो मया न च रक्षिता। निधनम् अपि च श्रुत्वा तस्यास्तथा एव मयि स्वता ननु यदुचितान् वत्सान् प्राप्तु नृपोऽत्र किं कारणम्? एष महासेनस्य सन्देशः। देव्याः सन्देशमिह अत्र भवती कथयिष्यति। षोडशान्ता पुरज्येष्ठा पुण्या नगर देवता मम प्रवास दुःखार्ता मार्ता कुशलिनी ननु। आरोगा भट्टिनी भर्तारं सर्वगतं कुशलं पृच्छति। सर्वगतं कुशलमिति ईदृशं कुशलं मे इदानीं भर्ता अतिमात्रं सन्तप्तुम्। धार्यत्वारपुत्रः धार्यत्वा उपरताप्यनुपरता महासेनपुत्री एवं अनुकंप्यमान आर्यपुत्रेण अथवा कहकं शक्तो रक्षितुं मृत्युकाले रजुच्छेदे के घटं धारयन्ति। एवं लोकस्तुल्य धर्मो वनानां काले काले छिद्यते रुह्यते च। आर्य, मामेवं महासेनस्य दुहिता शिष्या देवी च मे प्रिया। कथं सा न मया शक्या स्मर्तु देहान्तरेष्वपि। आह भट्टिनी, उपर्ता वासवदत्ता, मम वा महासेनस्य वा यादृशो गोपालक पालकौ तादृशमेव त्वं प्रथममेवाभिप्रेतो जामाते इति। एतन् निमित्तम् उज्जयिनी मानीतः। अनग्निसाक्षिकं वीणा व्यपदेशेन दत्ता। आत्मन चपलतया अनिवृत्त विवाह मंगलेव गता। अथ च आवाभ्यां तव च वासवदत्तायाश्च प्रतिकृति चित्र फलकायाम् आलिख्य विवाह निवृत्तः। एष चित्र फलकायां तं तव सकाशं प्रेषिताः। एतां दृष्ट्वा निर्वृत्तो भवा। अहो, अति स्निग्धम् अनुरूपं चाभिहितं तत्र भवत्या। वाक्यमेतत् प्रियतरं राज्यलाभशतादपि अपराधेष्वपि स्नेहो यदस्मासु न विस्मृतः। आर्यपुत्र, चित्रगत गुरुजनं दृष्ट्वा अभिवादयितुम् इच्छामि। पश्यतु पश्यतु भर्तृतारिका। हम अति सदृशी खल्व्यम् आर्याया आवन्तिकायाः। आर्यपुत्र, अति सदृशी खल्व्यम् आर्यायाः। न सदृशी सैवेति मन्ये। भो कष्टम् अस्य स्निग्धस्य वर्णस्य विपत्ति दारुणा कथम्। इदं च मुखमाधुर्ये कथं दूषित मग्निनना।
आर्यपुत्रस्य प्रतिकृति दृष्ट्वा जानाम्यहम् आर्यायाः सदृशी न वेति। आर्यपुत्रस्य प्रतिकृत्याः सदृशतया जानाम्यहम् आर्यायाः सदृश्यते। देवी चित्रदर्शनात् प्रभृति प्रहृष्टोद्विग्नाम् इव त्वां पश्यामि। किम्? आर्यपुत्र अस्याः प्रतिकृत्याः सदृशी इहैव प्रतिवसति। किं वासवदत्तायाः? आम्। तेन हि शीघ्रम् आनीयताम्। आर्यपुत्र मम कन्या भावे केनापि ब्राह्मणेन मम भगिनीकेति न्यासो निक्षिप्तः। प्रोषित भर्तृका परपुरुष दर्शनं परिहरति। तदा आर्य मया सहागतां दृष्ट्वा जानात् वा आर्यपुत्रः? यदि विप्रस्य भगिनी व्यक्तम् अन्या भविष्यति, परस्पर गता लोके दृश्यते रूपतुल्यता। जयन्तु भर्ता एष उज्जैन्यो ब्राह्मणः भट्टिन्या हस्ते मम भगिनीकेति न्यासो निक्षिप्तः। तं प्रतिग्रहीतुं प्रतिहारम् उपस्थितः। पद्मावती, किन्नु स ब्राह्मणः? भवितव्यम्। शीघ्रं प्रवेशताम् अभयन्तर समुदाचारेण स ब्राह्मणः। यद् भर्ता आज्ञापयति। पद्मावती, त्वमपि तामानय। यद् आर्यपुत्र आज्ञापयति। प्रच्छाद्य राजमहिषी नृपतेर्हितार्थं कामं मया कृतमिदं हितमित्यवेक्ष्य सिद्धेऽपि नाम मम कर्मणि पार्थिवोऽसौ किं वक्ष्यतीति हृदयं परिशंकितं मे। जयतु भवान् जयतु। श्रुतपूर्वैव स्वरः। भो ब्राह्मण, किं भवतः स्वसा पद्मावत्याः हस्ते न्यास इति निक्षिप्ता? अथ किम्? तेन हि त्वरताम् अस्य भगिनिका। एत्वेत्व आर्य प्रियं ते निवेदयामि। किं भ्राता ते आगतः? तिष्ठे, इदानीमपि स्मरति। जयत्वा आर्यपुत्रः, एष न्यासः। निर्याताय पद्मावती, साक्षिम् अन्नयासो निर्यातितव्यः। इहत्र भवान् रैभ्यः, अत्र भवति चाधिकरणं भविष्यतः। आर्य नियताम् इदानीम् आर्य। भो भर्तृदारिका वासवदत्ता। कथं? महसेनपुत्री देवी, प्रवेश त्वम् अभयन्तरं पद्मावत्या सह। न खलु प्रवेष्टव्यम्। मम भगिनी खल्वेश। किं भवानाः महासेनपुत्री खल्वेषाः? भो राजन्, भारतानां कुले जातो विनीतो ज्ञानवान् शुचि तन्नार्हसि बलात् धर्तुं राजधर्मस्य देशिका। भवतु, पश्यामस्तावत् रूपसादृश्यं संक्षिप्यतां जवनिका। जयतु स्वामी। आर्य,
जयतु आर्यपुत्रः अहि असौ योगन्धरायणः इयं महासेनपुत्री वासवदत्ता सत्यमिदं स्वप्नः सा भूयो दृश्यते मया अनयाप्येव मेवाहम् दृष्टया वञ्चितस्तदा स्वामिन् देव्यपनेन कृतापराधः खल्वहम् तत् क्षन्तुमर्हति स्वामी। योगन्धरायणो भवान् ननु मिथ्योन्मादैश्च युद्धैश्च शास्त्रदृष्टैश्च मन्त्रितैः भवद्यत्नैः खलु वयं मज्जमानाः समुद्धृताः। स्वामी स्वामी भाग्यानाम् अनुगन्तारो वयम्। अहो आर्य खल्वियम् आर्ये सखीजन समुदाचारिण अजानन्त्या अतिक्रान्तः समुदाचारः तत् शीर्षेण प्रसादयामि। तिष्ठो तिष्ठा विधवे उत्तिष्ठ अर्थे स्वं नाम शरीरमपराध्यते। अनुगृहीतास्मि। वयस्य योगन्धरायण देव्यपनये का कृता ते बुद्धिः? स्वामी कौशाम्बी मात्रं परिपालयामीति। अथ पद्मावत्या हस्ते किं न्यासकारणम्? पुष्पक भद्रादिभिरादेशिकैरदिष्टा स्वामिनो देवी भविष्यति इति। इदमपि रुम्णवता ज्ञातम्। स्वामिन् सर्वैरेव ज्ञातम्। अहो शठः खलु रुम्णवान्। स्वामिन् देव्याः कुशल निवेदनार्थम् अद्यैव प्रतिनिवर्तताम् अत्र भवान् रैभ्यो अत्र भवति च। न न सर्वम् एव वयं यस्यामो देव्या पद्मावत्या सह। यदाज्ञापयति स्वामी। वयम् अस्यामः। भवन्तर्जसो गावः परिचक्रं प्रशाम्यतु। भवन्तर्जसो गावः परिचक्रं प्रशाम्यतु। इमामपि महिं कृतसनां राजसिंह प्रशांस्तु नः। इमामपि महिं कृतस्नां राजसिंह प्रशांस्तु नः। इमां सागरपर्यन्तां हिमवद्विन्द्यकुण्डलाम्। इमां सागरपर्यन्तां हिमवद्विन्द्यकुण्डलाम्। महिमेकात्पत्राङ्कां राजसिंह प्रशास्तु नः। महिमेकात्पत्राङ्कां
प्रशंस्तु नः